धारयाडि भावद्वेदोधे विश्वसतु मेधामनीषे मावशिदागं समीची सर्वमायुरयाणि सर्वमायुरयाणि आभिर्गीर्भिर्यदो नो नमाप्याय हरिवर्धमानः आदु अवचोर्ध्वात्तादु अवाधरात्तादु सर्वतो मां बाहि बाहि समन्तादु मम वाङ्मयस्त्वं चिन्मयः ममान्नमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽनित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं विष्णुस्त्वं वायुस्त्वं नवासं ब्रह्म भूर्भुवस्वरूपं गणादीं पूर्वमुच्चार्य अनुस्वारः परतरः अध्ययनं तुलसितं कारेण वृद्धम् एतत्त्वम् अकारो मध्यमरूपम् अनुस्वारस्य अन्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धि तैषा गणेशी विद्या निषिद्गायत्री छन्दः श्रीमहागणपतिर्देवता ओं गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं प्रमोदाय नमः मोदकप्रियाय नमः धृतिमते नमः मतिमते नमः कामिने नमः कवित्वपनसप्रियाय नमः ओं ब्रह्मचारिणे नमः ब्रह्मरूपिणे नमः ओं ब्रह्मविदे नमः ब्रह्मानन्दे ब्रह्म